सद्गते सत्कृते सत्ता सद्भूति सत्परायणः शूरसेनो यजश्रेष्ठ सन्निवास श्रिया पुनः भूतावासो वासुदेव सर्वासु निरयो नरः दर्पः दर्पदो दृप्तो दुर्दरोऽथ पराजितः विश्वमूर्तिर्महामूर्तिर्वित्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति शतानः एकोनैक समक्तव्यम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमशून्यो वृथाशीलचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकगृह सुमेधा मेधयो धन्य सत्यमेधाधराधरः तेजोरुषो दिविधरः सर्वशस्त्रकृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मोर्धिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपाद समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः सुताङ्गो लोकसारङ्ग सुतन्तु स्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दर सुन्दो रत्ननाभ सुलोचनः अर्को वाजसनशृङ्गे जयन्तः सर्वविद्यये सुवर्णविन्दुरक्षोदय सर्ववागीश्वरेश्वरः महाकलो महागर्तो महाभूतो महानिभिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निरः अमृताशोमृतोऽपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुनिश्चत्रुलापनः न्यक्रोधो दुम्भगोश्वस्तश्चानुराग्रशोधनः सहस्राति सप्तजिह्वः सप्तयधा सप्तवाहनः अमूर्तिर्हनुभोजिन्यो भयकृद्भयनाशनः अनुर्बृहत्कृशस्तूनो गुणभृन्निर्गुणो महान् अकृतस्मकृतस्वास्य प्राग्वंशो वंशवर्धनः मानवृत्थितो योगी योगेश सर्वकामदः आश्रमश्रमरक्षाम सुपर्णो वायुवाहनः धनुर्धनो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय व्याघोरभ्यकृत्प्रीतिवर्धनः विहाय सकतिर्ज्योतिर्सुरुचिर्हुतमुग् विभुः रविर्विरोचनः सूर्य सविकालविलोचनः अनन्तो हुतभूर्भोक्ता सुपदो नैकजो गजः अनिर्विण्णः सदा महर्षे लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलप्ययः स्वस्तिरः स्वस्ति गुरुस्वस्ति स्वस्तिभो स्वस्ति दक्षिणः अरोधकुण्डले चक्रे विक्रम्युर्निदशासनः शब्दादिकः शब्दसः शिशिरशर्वरीकरः अक्रोरप्येषदो दक्षो दक्षिणक्षमिडाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरोपोऽनन्तश्रीर्जितमन्यनुभयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनार्यभुर्भुः लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः स प्रजागरः ऊर्ध्वगसत्पदाचार प्राणः प्रणवपणः प्रमाणम् प्राणनिलय प्राणवृत्प्राणजीवनः तत्त्वम् तत्त्वविवेकात्मा जन्ममृत्युजरादिकः ऊर्ध्ववस्वस्तनुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञभृद्यज्ञे यज्ञभृग्यज्ञसाधनः यज्ञाङ्गकृद्यज्ञगुह्यमन्नमन्नादरेव च आत्मयोनिश्वयम् जातो वैकारः सामगायनः देवकीनन्दनः स्रष्टा यदेशः पापनाशनः शङ्खभृङ्गन्दके चक्रे शारङ्गः
పాడిన